नियतिकृत नियम रहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिम् आदधति भारती कवेर्जयति। गते दिने अप्रस्तुत प्रशंसायाः अलङ्कारस्य यत् प्रथमम् उदाहरणं वर्तते तद् विषये उक्तम्। याता किं न मिलन्ति सुन्दरी इत्यादि पद्यम् अस्ति। अत्र अप्रस्तुत प्रशंसायाः प्रथमम् उदाहरणं वर्तते। अत्र कार्यं प्रस्तुतम् अस्ति, किन्तु अप्रस्तुतं कारणं यत्र उक्तं वर्तते। कार्यं किम् अस्ति? कश्चित् नायकं पृष्टवान् यत् मया श्रुतं यत् त्वं प्रवासं करिष्यसि, किन्तु तव प्रवासः न जातः, अद्यापि त्वं गृहे तिष्ठसि। तत् प्रश्नः कृतः वर्तते, त्वं प्रवासात् कथं निवृत्तः? तर्हि उत्तरम् एतदेव दातव्यम् यत् आम्, अहं प्रस्थानात् निवृत्तः अस्मि। प्रश्नः अस्ति, प्रस्थानात् किमिति निवृत्तः असि? तर्हि वक्तव्यम् आसीत् अहं प्रस्थानात् निवृत्तः अस्मि। अत्र प्रवासगमनात् निवृत्तिः वर्तते कार्यम्। तदेव प्रश्न विषयतया प्रस्तुतम् अस्ति। तर्हि कार्यं पृष्टं वक्त्रा नायकेन कार्यस्य कारणम् उक्तम्। प्रस्थान निवृत्तेः कारणम् उक्तम् यत् मम प्रियायाः भावी मरणे उत्साहः जातः। तस्मादेव कारणात् अहं प्रवासात् निवृत्तः। प्रियायाः भावी मरणोत्साहः कारणं वर्तते। कस्य? प्रस्थानात् निवृत्तेः। प्रियया सूचितं यत् अहं मरिष्यामि। एतद् मया यदा ज्ञातं तदा प्रस्थानाय कृतः निश्चयः मया त्यक्तः। प्रस्थानात् अहं निवृत्तः। एवं प्रस्थान निवृत्ति रूपे कार्ये प्रस्तुते सति
याता किम न मिलन्ति सुंदरी इत्यादिना प्रियतमायाः भावी मरणोत्साहः कारणत्वेन उक्तः। तो अस्मिन् पद्ये भावी मरणोत्साहः अप्रस्तुतं कारणम् अभिहितम्। अनेन अप्रस्तुतेन कारणेन प्रस्थान निवृत्ति रूपः कार्यपदार्थः प्रस्थान निवृत्ति रूपं कार्यं व्यंग्यं भवति। अप्रस्तुत प्रशंसायाम् अप्रस्तुतस्य वर्णना भवति। अप्रस्तुतस्य वर्णनया प्रस्तुतस्य अवगतिः भवति। एवं अत्र कार्ये प्रस्तुते सति प्रस्थान निवृत्ति रूपे कार्ये प्रस्तुते सति तदन्यस्य प्रस्थान निवृत्ति रूप कार्यात् भिन्नस्य भावी मरणोत्साह रूपस्य कारणस्य वचः अस्ति। अतः अत्र कारण वर्णनेन कार्यस्य अवगतिः भवति, ज्ञानं भवति। अप्रस्तुतस्य भावी प्रिया भावी मरण रूपस्य कार्यस्य कारणस्य ज्ञानेन तत्कार्यं प्रस्थान निवृत्ति रूपं यदस्ति तत् व्यज्यते। अतः इह अप्रस्तुत प्रशंसायाः प्रथमः प्रकारः भेदः अस्ति। पुनः द्वितीयं प्रकारं वदति कारणे प्रस्तुते सति निमित्ते प्रस्तुते सति तदन्यस्य निमित्तात् भिन्नस्य अप्रस्तुतस्य कार्यस्य वचः यत्र भवति तत् उदाहरणं दीयते। पूर्वस्मिन् उदाहरणे वृत्तौ लक्षणम् एवं संघटितं वर्तते। अत्र प्रस्थानात् किमिति निवृत्तोऽसि इति कार्ये पृष्टे प्रश्न विषये कार्ये प्रस्तुते सति अप्रस्तुतं कारणम् अभिहितं। भावी प्रिया मरणोत्साह रूपं कारणम् अभिहितम् अभिधया वर्णितं प्रतिपादितम् इत्यर्थः। राजन राजसुता इत्यादि पद्ये कारणम् एव वर्तते प्रस्तुतम् तत्कार्यं वर्तते अप्रस्तुतम्। तत्कारणं प्रस्तुतं तत्र नोच्यते अपितु अप्रस्तुतं कार्यम् एव उच्यते। अत्र श्लोकः अस्ति
राजन् राजसुता न पाठयति माम् दिव्योऽपि तूष्णीं स्थिताः कुब्जे भोजय मां कुमार सचिवैः नाद्यापि किं भुज्यते इत्थं नाथ शुकस्तवारि भवने मुक्तोद्भगैः पंजरात् चित्रस्थानवलोक्य शून्य बलभौ एकैक मा भाषते। अत्र कश्चन राजानं कथयति कि राजन, हे नाथ, हे स्वामिन्, तवारि भवने, तव अरीणां शत्रूणां भवने गृहे शुकः वर्तते। स शुकः एकैकम् आभाषते, प्रत्येकं वदति। कीदृशः सः शुकः वर्तते? तस् मुक्तः वर्तते। कस्मात् पंजरात्? कैः तो अध्वगैः पथिकैः, पथिकैः पंजरात् मुक्तः शुकः तव शत्रूणां भवने एकैकम् आभाषते। तत्र कुत्र भवने? तशून्य बलभौ। बलभी शब्दस्य अत्र अर्थः शुद्धान्तः राज्ञीनां निवासः। अयमपि अर्थः भवति। एवं भवनस्य उपरि यत् गृहं भवति, सौधस्य भवनस्य उपरि विद्यमानं गृहं बलभिः उच्यते। अतः अत्र शुद्धान्त रूपः अपि अर्थः राज्ञीनां निवासः यत्र भवति सोऽपि अर्थः ग्रहीतुं शक्यते। एवं उपरितने भवने, उपरितने गृहे इत्यपि अर्थः। शुद्धान्ते बलभीचन्द्र शाले सौधोर्ध्व वेश्मनि इति कोशः अस्ति। तर्हि उपरितन गृहे अथवा राज्ञीनां निवासे सः पथिकैः पंजरात् मुक्तः शुकः प्रत्येकम् आभाषते। किं कृत्वा? अवलोक्य, दृष्ट्वा। कान् दृष्ट्वा? तच्चित्रस्थान दृष्ट्वा। चित्ररूपाः ये सन्ति तान् चित्रे स्थितान् दृष्ट्वा वदति, हे नाथ, तव शत्रुगृहस्य अहं वार्तां समाचारं वदामि कि शत्रूणां गृहे पालितः एकः शुकः आसीत्। स शुकः पंजरात् मुक्तः तत्र गृहे चित्रितान् पश्यति। तो शुकः किं भाषते? तस्मिन् उपरितन गृहे राज्ञीनां निवासे वा शुकः
राज्ञः चित्रं पश्यति, शत्रुभूतः यः राजा तस्य चित्रं पश्यति, तर्हि चित्रं चित्रभूतं चित्रितम् एव राजानं वदति, हे राजन् इयं राजसुता या वर्तते कुमारी राजकुमारी सा मां न पाठयति, अद्य किं जातं यत् एषा राजकुमारी मां न पाठयति, राजकुमारी अपि तत्र चित्रिता वर्तते। एवं ये याः देव्यः सन्ति, याः राज्ञः सन्ति, ताः अपि तूष्णीमेव यत्र स्थिताः सन्ति, मौनम् आश्रिताः सन्ति, ताः अपि किमपि मां न वदन्ति। एषा या कुब्जा वर्तते, तो कुब्जापि तत्र चित्रिता अस्ति, तो एषा या कुब्जा वर्तते तां कुब्जां प्रति गत्वा स वदति, हे कुब्जे मां भोजय, मह्यं भोजनं देहि, त्वमेव प्रतिदिनं भोजनं ददासि, किन्तु अद्य किं जातं, तो हे कुब्जे मां भोजय। पुनः राजकुमारस्य चित्रं पश्यति, तर्हि कथयति, हे कुमार सचिवैः साकं मन्त्रिभिः साकं अद्यापि त्वया किं न भुज्यते, त्वया कस्मात् कारणात् भोजनं न क्रियते। स्ववयस्यैः मित्रैः सह भवान् कथं न भुङ्क्ते भोजनं करोति। एवं शत्रुभवने यः मुक्तः पंजर मुक्तः शुकः वर्तते, स शुकः चित्रितान् राजादीन् पश्यति, तो चित्रितं राजानं प्रति वदति कि एषा या राजकुमारी वर्तते सा मां न पाठयति इत्यादि। अत्र शुकस्य चित्रितेषु राजादिषु भ्रमः भवति यत् अयं वास्तवः राजा, एषा वास्तवी राजकुमारी, एताः वास्तव्यः देव्यः सन्ति, एवं कुब्जापि यथार्थभूता वर्तते। तत्र भ्रमः भवति, चित्रस्थेषु जीवित राजादि भ्रमः अत्र जायते। अतः भ्रान्तः शुकः चित्रस्थान राजादीन् प्रति एवं वदति। इत्थम् अत्र पद्यस्य अभिप्रायः भवति। अत्र वक्ता वर्णनीयं कंचन राजानं प्रति तस्य राज्ञः शत्रुभवने इदानीं किं भवति इति वर्णयति इति वक्त्रा अत्र वर्णितम् अस्ति। अत्र वस्तुतः प्रसंगः वर्तते यत्
वर्णनीयः राजा वक्तारं पप्रच्छ पृष्टवान् यत् मम शत्रुभवनस्य का वार्ता वर्तते, कः उदन्तः अस्ति इति राजा पृष्टवान्। तदा वक्त्रा वक्तव्यं भवति कि इदानीं तव शत्रवः निज भवने न सन्ति, शत्रूणां भवनं शून्यं वर्तते, तव शत्रवः त्वद्भयात् पलाय्य गताः क्वचित् अरण्यं प्रविष्टाः अन्यत्र पर्वतगुहां वा प्रविष्टाः इति वक्तव्यं वर्तते। अत्र प्रसंगं वदति मम्मटः कि प्रस्थानोद्यतं भवन्तं ज्ञात्वा हे नाथ यदा त्वं युद्धाय प्रस्थाने उद्यतः जातः तदा प्रस्थानोद्यतं भवन्तं श्रुत्वा त्वदरयः तव शत्रवः सहसा एव पलाय्य गताः, पलायनं कृत्वा ते अरण्यादि स्थानं प्रविष्टाः। तो शत्रूणां पलायनम् अत्र वर्तते प्रस्तुतम्, किन्तु अत्र कविना शत्रुपलायनस्य यत् कार्यं वर्तते, शत्रुपलायनस्य कार्यं वर्तते किं कि राजभवनं शून्यम् अस्ति, तत्र पथिकाः विश्राम्यन्ति, तत्र एकः पालितः शत्रुभिः पालितः शुकः तिष्ठति, स शुकः पञ्जरात् पान्थैः मुक्तः। स शुकः तस्मिन् भवने चित्रितान् तव शत्रून् दृष्ट्वा एकैकं वदति कि हे राजन्, भवान् कथं तूष्णीं तिष्ठति, राजसुता मां न पाठयति इत्यादि वदति। तो शत्रु पलायनं कारणं वर्तते, तस्मादेव शत्रुभवनं शून्यं जातं, तत्र शुकः मुक्तः और शुकः एवं भ्रान्तः सन् सर्वान् चित्रितान् राजादीन् प्रति वदति। अत्र शत्रुपलायन रूपं कारणं निमित्तं प्रस्तुतं वर्तते, किन्तु तत् कारणं यत्र नोक्तम् अपितु शत्रुपलायन रूपस्य कारणस्य यत् कार्यं वर्तते अध्वगमुक्तेन शुकेन प्रत्येकं प्रति चित्रस्थान प्रत्येकं प्रति एवं भाषणं यत् कार्यं वर्तते तत् कार्यम् अभिहितम्। सुखकर्तृकम् एतादृशं भाषणं पलायनस्य कार्यभूतं वर्तते, तर्हि
शुककर्तृकम् एतादृशं यत् भाषणं तत् अप्रस्तुतं कार्यम् अत्र पद्ये प्रतिपादितं वर्तते। अतः अस्मिन् पद्ये अप्रस्तुतस्य शुककर्तृकैतादृशभाषणस्य कार्यस्य प्रशंसा अस्ति। अतः अत्र अप्रस्तुत प्रशंसायाः द्वितीयः भेदः वर्तते। निमित्ते प्रस्तुते सति तर्हि यत्र शत्रुपलायन रूपे निमित्ते कारणे प्रस्तुते सति तदन्यस्य शत्रुपलायन रूप कारणात् भिन्नस्य शुककर्तृकैतादृश संभाषणस्य वचः वर्तते। एतत् कार्यवर्णनेन अत्र प्रस्तुतस्य कारणस्य अवगतिः भवति। अतः अत्र द्वितीयः भेदः वर्तते। अत्र प्रस्थानोद्यतं भवन्तं ज्ञात्वा सहसैव त्वदरयः पलाय्य गताः इति कारणे प्रस्तुते शत्रुपलायन रूपे कारणे प्रस्तुते सति कार्यं सुखकर्तृकं तादृशं संभाषणम् उक्तं निबद्धम् इह अस्ति। एवं द्वितीयः प्रकारः अत्र संगच्छते। पुनः तृतीयः प्रकारः अस्ति, तृतीयः भेदः वर्तते। विशेषे प्रस्तुते सति तदन्यस्य विशेषाद् भिन्नस्य अर्थात सामान्यस्य वचः तृतीयः अप्रस्तुत प्रशंसा प्रकारः अस्ति। तस्य वर्णनं वर्तते भल्लट कवि कृतं वर्तते भल्लट शतकं। तत्र एतत् पद्यम् अस्ति। अत्र कश्चित् वक्ता कञ्चित् श्रोतारं प्रति कथयति। श्रोता यः वर्तते स कस्यचित् मूर्खस्य चरितेन यति विस्मितः वर्तते। श्रोता स वक्तारम् उक्तवान् कि स एतादृशः मूर्खः वर्तते, मम आश्चर्यं भवति। तदा वक्ता तं श्रोतारं वदति कि भवान् तस्य मूर्खस्य एतावदेव चरितं जानाति। तस्य मूर्खतायाः प्रकर्षस्तु अन्यः अपि वर्तते, सोऽपि भवता ज्ञातव्यः। तत्र उक्तं वर्तते कि त्वम् एतत् तस्य मुखात् कियत् त्वया अस्य कस्यचन तृतीयस्य पुरुषस्य मुखात् तस्य मूर्खस्य विषये कियत् श्रुतम्, अर्थात
किम श्रुतम अधिकम न श्रुतम त्वया तु एतावदेव श्रुतम यत् अयम तादृशः मूर्खः वर्तते स कमलिनी पत्रे जलकणं दृष्टवान् तत्र जलकणं स मूर्खः मुक्तामणिं ज्ञातवान् कि अरे मया तु मणिः लब्धः अस्ति तु कमलिनी पत्रे हिमकणः वारिकणः वर्तते किंतु स मुक्तामणिं मत्वा स्पृष्टवान् किंतु स्पर्शे जाते सति जलम तत्र पतितं तर्हि स चिंतितः जातः अतः कथयति एतत् तस्य मुखात् त्वया कियत् श्रुतं यत् स जडः स मूर्खः कमलिनी पत्रे वारिणः कणं जलस्य कणं मुक्तामणिः इति अमंस्त मुक्तामणिः वर्तते मौक्तिकं वर्तते इति अमंस्त। तो हे मित्र त्वया तस्य जडस्य विषये जत एतत् श्रुतं कस्यचित् मुखात् कि अयं तादृशः मूर्खः यः कमलिनी पत्रे स्थितं जलकणं मुक्तामणिं मन्यते मुक्तामणिम् अयम् अमंस्त। एतावदेव नास्ति शृणु अस्मादपि अन्यत् शृण्वन्यदस्मादपि तो अस्मादपि अन्यत् किमपि शृणु तस्य ततोपि अधिकं मौर्ख्यं वर्तते मूर्खता सा त्वया मूर्खता ज्ञातव्या। इदानीं मुक्तामणिं तु स बारीकणं मतवान् किन्तु अंगुल्याः अग्रभागस्य जा लघु क्रिया जाता अल्पः जः स्पर्शः जातः तेन स वारिकणः विलीनः जातः यदा स ग्रहीतुं गतः तदा वारिकणः विलीनः जातः। इदानीं स मूर्खः वदति कि अरे मया तु मुक्तामणिः दृष्टः किन्तु यदा अहम् आदातुं यत्नं कृतवान् तदा स मुक्तामणिः कुत्रापि उड्डीय गतः। एवं चिन्तया स रात्रौ निद्रां न लभते कि मम मुक्तामणिः कुत्र गतः मुक्तामणिः एव तत्र आसीत् किन्तु यदा अहं स्पृष्टवान् तदा मुक्तामणिः उड्डीय उड्डयनं कृत्वा क्वचित् गतः। अहं दुर्भाग्यशाली वर्ते इति अंतः शुचाय अंतः शोकेन स अनुदिनं न निद्राति प्रतिदिनं स निद्रां न लभते। तो एतत् तस्य मुखात् कियत् कमलिनी पत्रे कणं वारिणो यन्मुक्तामणिरित्यमंस्त स जडः शृण्वन्यदस्मादपि अंगुल्यग्रलघुक्रिया प्रविलयिन्यदादीयमाने शनैः कुत्रोड्डीय गतो ममेत्यनुदिनं निद्राति नान्तः शुचा। अंगुल्याः अग्रभागः जः वर्तते तो अग्रभागस्य जा लघुः क्रिया लघ्वी क्रिया तया क्रियया प्रविलयिनी प्रविलयन स्वभावे
आदीयमाने तस्मिन् जलकणे शनैः आदीयमाने तत्रापि शनैः शनैः स गृहीतवान् तथापि उड्डीय स गतः इति निद्रया इति चिन्तया स निद्रां न लभते इति एतत् पद्यस्य भावः वर्तते। अत्र कस्यचन मूर्खविशेषस्य वर्णनं वर्तते। मूर्खविशेषस्य व्यवहारः वर्णितः अस्ति। स जडः, तो स इत्यनेन कश्चन मूर्खविशेषः विवक्षितः अस्ति। अत्र प्रसंगः कस्यचित् मूर्खविशेषस्य नास्ति, अपितु प्रसंगः वर्तते मूर्खसामान्यस्य। तत्र चर्चा चलति, प्रसंगः वर्तते, तत्र विचारः जातः केनचित् उक्तं कि ये जडाः भवन्ति तेषां ममत्वम् अस्थाने भवति। अनुचिते स्थाने अनुचिते वस्तुनि ममत्वं भवति, तुच्छे वस्तुनि ममत्वं भवति जडानाम्। अस्थाने जडानां ममत्व संभावना भवति। जडाः अनुचिते पदार्थे ममत्वं धारयन्ति, इदं मम इदं मम। अत्र सामान्य जडानां प्रसंगः प्रस्तुतः अस्ति, किन्तु विशेष मूर्ख विशेषस्य जड़ विशेषस्य अत्र वर्णनं वर्तते। तो जड़ विशेषः यः वर्तते स जड़ विशेषः अप्रस्तुतः अस्ति। एवं जड़ सामान्य चरिते प्रस्तुते सति अत्र जड़ विशेषस्य प्रशंसा वर्णनम वर्तते। इत्थम यह सामान्ये जड़ सामान्ये मूर्ख सामान्ये प्रस्तुते अस्थान ममत्व भाजाम साधारण जड़ानां प्रसंगः यत्र वर्तते। अतः जड़ सामान्ये प्रस्तुते सति तद्भिन्नस्य तदन्यस्य जड़ सामान्यात् अन्यस्य जड़ विशेषस्य वचः अत्र अस्ति। अतः अत्र अप्रस्तुत प्रशंसायाः तृतीयः प्रकारः विद्यते। अग्रे चतुर्थः प्रकारः उच्यते। सुहृद्वधू वाष्पजल प्रमार्जनं करोति वैर प्रतियातनेन यः स एव पूज्यः स पुमान् स नीतिमान् सुजीवितं तस्य स भाजनं श्रियः। चतुर्थः प्रकारः वर्तते विशेषे प्रस्तुते सति तदन्यस्य विशेष भिन्नस्य वचः अत्र भवति। तत्र इदं पद्यम् उदाहृतम्। अत्र प्रसंगः वर्तते कृष्णेन नरकासुरः हतः। ततः नरकासुरस्य सुहृत् शाल्वः अतीव दुःखितः जातः।
मित्रे हते विसन्नः यः शाल्वः वर्तते तं शाल्वं प्रति कश्चित् मंत्री कथयति अथवा कश्चिदन्यः हितैषी शाल्वस्य हितैषी शाल्वं प्रति वदति यः शाल्वः नरकासुरवधेन अतीव विषण्णः वर्तते। तो स शाल्वं प्रति वदति यत् यः वैरप्रतियातनेन सुहृदवधू वाष्पजल प्रमार्जनम करोति, जह पुरुषः वैरप्रतियातनेन वैरस्य शोधनेन प्रतीकारेण सुहृदवधूनां मित्रवधूनां मित्रस्त्रीणां वाष्पजलस्य अश्रुजलस्य मार्जनं करोति, अश्रुप्रोञ्छनं करोति, स एव वस्तुतः पूज्यः भवति, स एव वस्तुतः पुमान् वर्तते, पुरुषः वर्तते, तस्य एव पुरुषत्वं सार्थकं भवति, स एव वस्तुतः नीतिमान् वर्तते, नीतिं जानाति, नयज्ञः स वर्तते, और तस्यैव जीवनं जीवितं वस्तुतः सफलं सार्थकं भवति, सुजीवितं तस्य एव अस्ति, जीविते शोभनत्वं तस्य एव भवति, स एव श्रियः भाजनं भवति, श्रियः पात्रं भवति, लक्ष्म्याः पात्रं भवति। अर्थात यह कश्चित् पुरुषः कृतापकारं वैरिणं निहन्ति, ततः स्वमित्रवधूनां शोकं यः हरति स एव वस्तुतः पूज्यः भवति, स एव पुरुषः वर्तते, स एव नीतिज्ञः वर्तते, तस्य एव जीवनं सफलं भवति, स एव लक्ष्म्याः पात्रं भवति इति अस्य पद्यस्य अभिप्रायः वर्तते। प्रसंगः अस्ति अत्र शाल्वं प्रति तन्मन्त्री परामर्शं ददाति, स कथयति तव मित्रं नरकासुरः आसीत्, नरकासुरः हतः, अतः तव मित्रस्य नरकासुरस्य याः वध्वः सन्ति, प्रियतमाः सन्ति, ताः विधवाः जाताः, तासां नेत्रेषु अश्रूणि सन्ति, तेषाम् अश्रूणां प्रमार्जनं त्वया कर्तव्यं। यः कृष्णः तव मित्रस्य अपकारं कृतवान्, तव मित्रम् अपकृतवान्, हतवान्, तस्य कृष्णस्य यदि वधः त्वया क्रियते, तदैव तव मित्रस्य नरकासुरस्य वधूनां शोकः नङ्क्ष्यति, नेत्रेषु अश्रुजलानि यानि सन्ति तानि प्रोञ्छितानि भविष्यन्ति इति तस्य आशयः वर्तते। अत्र प्रस्तुतः वर्तते विशेषः, शाल्वः अस्ति विशेषः, नरकासुरः अस्ति विशेषः,
सुहृत् इत्यस्य स्थाने नरकासुरः विशेषः वर्तते। वैरशोधनकर्ता यत्र यदि भवेत् तर्हि शाल्वः अपि विशेषः वर्तते। कृष्णः जः मित्रस्य शत्रुः अस्ति सो कृष्णः अपि विशेषः अस्ति। तब प्रस्तुतः वर्तते अयम् अर्थः, यदि त्वं नरकासुरं निहत्य, यदि त्वं कृष्णं निहत्य नरकासुरवधूनां दुःखं प्रशमयसि तदा त्वं श्लाघ्यः प्रशंसनीयः, तदा एव त्वं पूज्यः भविष्यसि, तदा एव तव पुंस्त्वं सार्थकं, तव नीति ज्ञानं सार्थकं, तव जीवनं च सफलं, तदैव त्वं लक्ष्म्याः भाजनं भविष्यसि। तो एवं अत्र प्रस्तुतः अस्ति विशेषः, किन्तु उक्तं किं यत्र कस्यचित् नाम न गृहीतं, कस्यचित् न सुहृदः नाम गृहीतं, न शत्रोः नाम गृहीतं, तर्हि सामान्येन उक्तम्। एषा सूक्तिः सर्वत्र वक्तुं शक्यते। वाच्यार्थः यः अत्र वर्तते स साधारणः सामान्य रूपः वर्तते कि यः कश्चिदपि पुरुषः शत्रुं निहन्ति, शत्रु बधूनां शोकं हरति, स एव पूज्यः भवति इत्यादि। एवं यह कृष्ण हननेन नरकासुर बधू दुख प्रशमनेन च त्वं श्लाघ्यः त्वं प्रशंसनीयः इति विशेषे प्रस्तुते सति अत्र सामान्यं तदन्यस्य तद्भिन्नस्य सामान्यजनस्य वचः उक्तिः यत्र वर्तते, अतः अत्र चतुर्थः प्रकारः अस्ति। तदेव उच्यते वृत्तौ। वृत्तौ अत्र कृष्णं निहत्य नरकासुरवधूनां यदि दुःखं प्रशमयसि तत् त्वमेव श्लाघ्यः इति विशेषे प्रकृते सामान्यम् अभिहितम्। पंचमः प्रकारः वर्तते तुल्ये प्रस्तुते सति तुल्यस्य अप्रस्तुतस्य वचः। पंचमी अप्रस्तुत प्रशंसा वर्तते। तत्र उच्यते तुल्ये प्रस्तुते सति तुल्यस्य अप्रस्तुतस्य अभिधाने अभिधया प्रतिपादने त्रयः प्रकाराः भवन्ति। अर्थात तुल्याभिधाने यत्र त्रयः प्रकाराः सन्ति तत्र क्वचन श्लेषः भवति, क्वचन समासोक्तिः भवति, क्वचन च सादृश्य मात्रं वा भवति। तो श्लेषेन समासोक्त्या सादृश्य मात्रेण वा तुल्यात् तुल्यस्य आक्षेपः भवति। अतः उक्तम् तुल्ये प्रस्तुते तुल्याभिधाने त्रयः प्रकाराः श्लेषः समासोक्तिः सादृश्य मात्रं वा तुल्यात् तुल्यस्य हि आक्षेपे व्यंजनया बोधने हेतुः
कारणं भवति। तत्र क्रमेण उदाहरणानि दीयन्ते। तत्र प्रथमं पद्यं वर्तते पुंस्त्वादपि प्रविचलेत् यदि यद्यधोपि यायात् यदि प्रणयनेन महानपि स्यात् अभ्युद्धरेत् तदपि विश्वमिति दृशीयं केनापि दिक् प्रकटिता पुरुषोत्तमेन। अत्र कश्चन मंत्री कंचन राजानं वदति कि भवतः राज्यं शत्रुना अपहृतं वर्तते, भवतः प्रजाः क्लेशिताः भवन्ति, भवतः स शत्रुभूतः राजा अतीव दुष्टः दुराचारी वर्तते, स भवतः प्रजाः क्लेशयति पीडयति। अतः भवान् सपत्नान् हत्वा शत्रून् हत्वा अथवा शत्रुं हत्वा स्वप्रजानां शोकस्य दुःखस्य उद्धारं करोतु, भवता तेषां दुःखम् उद्धरणीयम् इति कश्चित् मंत्री राजानं सपत्नहृतराज्यं शत्रुहृतराज्यं राजानं प्रति वदति। कश्चन मंत्री प्रस्तुतः अयं वर्तते, किन्तु यत्र अप्रस्तुतस्य विष्णोः वर्णनं क्रियते। तेन कथितं वर्तते कि पुरुषोत्तमेन, पुरुषोत्तम शब्दः वस्तुतः रूढ़िशक्त्या विष्णोः बोधकः। तो पुरुषोत्तमेन विष्णुना केनापि दिक् प्रकटिता, केनापि पद्धतिः कश्चन मार्गः दर्शितः। किं कः मार्गः? तो उच्यते विश्वम् अभ्युद्धरेत्, विश्वस्य उद्धारः कर्तव्यः, लोकस्य कल्याणं विधेयम् इति केनापि पुरुषोत्तमेन, केनापि अनिर्वचनीयेन आनंदस्वरूपेण वा पुरुषोत्तमेन भगवता ईदृशीयं दिक् प्रकटिता। सा दिक् अस्ति विश्वम् अभ्युद्धरेत्, विश्वस्य उद्धाराय कल्याणाय यदि पुंस्त्वं नश्यति तो नश्यतु नाम पुंस्त्वादपि प्रविचलेत्। यथा विश्वोद्धाराय भगवता मोहिनी रूपं गृहीतं तो पुंस्त्वात् चलितं तेन, तो पुंस्त्वादपि प्रविचलेत्। अथवा यदि अधोपि आयात्, अधः यदि पातालम् अपि गंतव्यं तर्हि पातालेपि गंतव्यं, रसातलम् अपि गंतव्यं। यथा विष्णुना बलेः निग्रहाय पातालं प्रापि पाताले प्रविष्टम्। प्रणयने न महानपि स्यात्, प्रणयनम् अत्र याचना,
तो याचना कर्णेन लाघवं भवति। अतएव श्रुति कथयति कि हे भगवन् तथा विधेयं यत् कस्यचिदपि पार्श्वे अहम याचनां न कुर्याम् हस्तं न प्रसारयेयम् मास्मजाचिस्म कंचन। किंतु यत्र प्रतिपादितं महापुरुषस्य पुरुषोत्तमस्य विष्णोः अस्ति यदि विश्वस्य उद्धारः कर्तव्यः तर्हि याचकः अपि भवेत्। यदि याचने कृते तुच्छता भवति तर्हि सा तुच्छतापि स्वस्मिन् स्वीकार्या। तो प्रणयने न महानपि स्यात् तम न भवतु। एवं पुंस्त्वं यदि त्यक्तव्यं भवति तर्हि पुंस्त्वम् अपि त्यक्तव्यं, स्त्रीत्वं स्वीकरणीयम्। ऊर्ध्वगतिः यदि नास्ति तर्हि अधोदेशेऽपि गन्तव्यं, पातालेऽपि गन्तव्यम्। एवं याचने कृते यदि विश्वस्य उद्धारः भवति तर्हि याचनया स्वस्मिन् अमहत्वम् अपि लघुत्वम् अपि सम्पादनीयम्। अभ्युद्धरेत् तदपि विश्वमिति दृशीयम्। यदि एवं स्यात् तदापि विश्वम् अभ्युद्धरेत् इति ईदृशीयम् दिक् केनापि पुरुषोत्तमेन प्रकटिता। अत्र पुरुषोत्तम शब्देन विष्णुः अभिहितः। तो विष्णोः यत्र प्रसंगः नास्ति वस्तुतः तस्य राज्ञः प्रसंगः वर्तते कि भवतः प्रजाः सीदन्ति, अतः तासां प्रजानाम् उद्धारः कर्तव्यः, शत्रवः व्यापादनीयाः इति। अनेन प्रस्तुतः राजा अपि बोध्यते। तो राजा प्रस्तुतः यत्र बोध्यते सोऽपि पुरुषेषु उत्तमः वर्तते। तं कथयति यदि स्त्रीवेषम् अपि विधाय शत्रुपक्षे गत्वा तस्य शत्रोः रहस्यं यदि ज्ञातव्यं तर्हि ज्ञातव्यम् एव। यदि नीचम् अपि कर्म लोकदृष्ट्या गर्ह्यम् अपि कर्म यदि कर्तव्यं भवति अधोगमनं तदापि गन्तव्यम् एव। और याचना यदि कर्तव्या कि कश्चित् राजा भवतः प्रबलः वर्तते तो तस्य पार्श्वे यदि याचना कर्तव्या तो याचनापि कर्तव्या कि मम साहाय्यं कुरु मदीयाः प्रजाः इदानीं शत्रुभिः वशीकृताः सीदन्ति च। एवं अत्र श्लेषेण अत्र अर्थश्लेषः वर्तते। पुरुषोत्तम पदम् अभिधावृत्या तु भगवन्तं बोधयति, किन्तु पुरुषयोः उत्तमः पुरुषोत्तमः इत्यत्र या पुरुषेषु उत्तमः इति दृष्ट्या तं राजानम् अपि बोधयति अवयवशक्त्या। तो अवयवशक्तेः अपेक्षया समुदायशक्ति बलीयसी भवति। अतः वाच्यः अत्र वर्तते विष्णुरूपः अर्थः, किन्तु तेन प्रस्तुतः व्यङ्ग्यः भवति कश्चन राजा कि त्वयापि एतत् एवं कर्तव्यम्। तत्र विष्णौ एवं तत् प्रकृते राजनि पुंस्त्वात् प्रविचलनम् अधोगमनम् प्रणयनम् विश्वोद्धरणं च एते साधारण धर्माः सन्ति। विष्णोऽपि वक्ता राजनी अपि बोधयितुं प्रवर्तते। तो भवती अपि एतानि स्युः एवं भवद्भिः कर्तव्यम्। ते एवं विष्णुतुल्यस्य अप्रस्तुतस्य कथनेन प्रस्तुतस्य
कस्यचन राज्ञः यत्र प्रतीतिः भवति अतः अत्र तुल्ये प्रस्तुते अप्रस्तुतस्य तुल्यस्य कथनम् अस्ति। प्रस्तुतः तुल्यः वर्तते, प्रस्तुतः राजा वर्तते, तत्तुल्यः एव विष्णुः अपि वर्तते, यतो हि पुंस्त्वाद्यचलनम् उभयत्र विवक्षितम् अस्ति। एवं अत्र श्लेषः वर्तते, अर्थश्लेषः पुंस्त्वादपि इत्यादौ शब्दानां पुंस्त्वादि शब्दानां पर्याय परिवृत्ति सहिष्णुत्वं वर्तते। अतः अर्थश्लेषवशात् अत्र अप्रस्तुत प्रशंसा विद्यते। अत्र अप्रस्तुतस्य प्रशंसया प्रस्तुतस्य या व्यक्तिः व्यञ्जनया प्रतीतिः भवति, अत्र ध्वनेः शंका न विधेया इति। यतो हि अत्र अप्रस्तुतः वर्तते विष्णुः। ध्वनिस्थले किं भवति कि प्रस्तुतः भवति, प्रस्तुतस्यैव कथनं भवति, किन्तु अप्रस्तुतस्य तत्र व्यङ्ग्यता भवति। अत्र तु अप्रस्तुतस्यैव कथनं वर्तते, अप्रस्तुत प्रशंसायाम् अप्रस्तुतस्य अभिधेयता भवति, प्रस्तुतस्य व्यङ्ग्यता भवति। किन्तु शब्दशक्ति मूलध्वनौ प्रस्तुतस्यैव अभिधेयता भवति, वाच्यता भवति, अप्रस्तुतस्य व्यङ्ग्यता भवति। एवं अत्र श्लेषवशात् अप्रस्तुत प्रशंसा वर्तते। अद्य एतावदेव, किंचित् अवशिष्टं वर्तते, तत् आगामिनि दिने भविष्यति। अद्य एतावदेव।